श्रीमद् रामायणे सुन्दरकाण्डे 19 सर्गः। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं ततो दृष्ट्वैव वैदेही रावणं राक्षसाधिपं प्रावेपदवरारोहा प्रवाते कदलीयत आचात्योदरमूरुभ्यां बाहुभ्यां च पयोधरौ उपविष्टा विशालाक्षी रुदन्ती वरवर्णिनी दशग्रीवस्तु वैदेहीं रक्षितां राक्षसीगणैः ददर्श सीतां दुःखार्तां नावं सन्नामिवार्णवे असंवृतायाम् आसीनां धरण्यां संश्रितव्रतां छिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः मलमण्डनदिग्धाङ्गीं मण्डनार्हाम् अमण्डितां मृणाली पङ्गदिग्देव विभाति च समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहयसंयुक्तैः यान्तीमिव मनोरथैः शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां दुःखस्यान्तम् अपश्यन्तीं रामां रामम् अनुव्रतां वेष्टमानां तथाविष्टां पन्नगेन्द्रवधूमिव धूप्यमानां ग्रहेणेव रोहिणीं धूमकेतुना वृत्तशीलकुले जाताम् आचारवति धार्मिके पुनः संस्कारम् आपन्नां जातामिव च दुष्कुले आभूतेन अपवादेन कीर्तिं निपतितामिव आम्नायानाम् अयोगेन विद्यां प्रशिथिलामिव सन्नामिव महाकीर्तिं श्रद्धामिव विमानितां प्रज्ञामिव परीक्षीणाम् आशा प्रतिहतामिव आयतीमिव विध्वस्ताम् आज्ञां प्रतिहतामिव दीप्तामिव दिशं काले पूजाम् अपहृतामिव पद्मिनीमिव विध्वस्तां हतशूरां चमूमिव प्रभामिव तमोद्भस्ताम् उपक्षीणामिवापगां वेदीमिव परामृष्टां शान्ताम् अग्निशिखामिव पौर्णमासीमिव निशां राहुग्रस्तेन्दुमण्डलाम् उत्कृष्टपर्णकमलां विद्रासितविहङ्गमां हस्तिहस्तपरामृष्टाम् आकुलां पद्मिनीमिव पतिशोकातुरां शुष्कां नदीं विस्रावितामिव परयामृजयाहीनां कृष्णपक्षनिशामिव सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानामिवोष्णेन मृणालीम् अचिरोद्धृतां गृहीतामालितां स्तम्भे यूतपेन विनाकृतां निष्पसन्तीं सुदुःखार्तां गजराजवधूमिव एकया दीर्घया वेण्या शोभमानाम् अयत्नतः नीलया नीरदापाये वनराज्यामहीमिव उपवासेन शोकेन ध्यानेन च भयेन च परीक्षीणां दृशां दीनाम् अल्पाहारां तपोधनाम् आयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवं समीक्षमाणां रुदतीमनिन्दितां सुपक्षतां रायतशुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीं प्रलोभयामास वधाय रावणः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 19 सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम।
आंजनेय मूर्ति की जय। सद्गुरुनाथ महाराज की जय।